आर्तिव्यक्त प्राक्तनज्ञानभक्तिः आर्तिव्यक्त प्राक्तनज्ञानभक्तिः आर्तिव्यक्त प्राक्तनज्ञानभक्तिः आर्तिव्यक्त प्राक्तनज्ञानभक्तिः शुण्डोत्क्षिप्तैः पुण्डरीकैः समर्चन् शुण्डोत्क्षिप्तैः पुण्डरीकैः समर्चन् पूर्वाभ्यस्तं निर्विशेषात्मनिष्ठम् पूर्वाभ्यस्तं निर्विशेषात्मनिष्ठम् स्तोत्रश्रेष्ठं सोऽन्वगादीत् परात्मन् स्तोत्रश्रेष्ठं सोऽन्वगादीत् परात्मन्. Now again let us repeat line by line slowly. आर्तिव्यक्त प्राक्तनज्ञानभक्तिः आर्तिव्यक्त प्राक्तनज्ञानभक्तिः शुण्डोत्क्षिप्तैः पुण्डरीकैः समर्चन् शुण्डोत्क्षिप्तैः पुण्डरीकैः समर्चन् पूर्वाभ्यस्तं निर्विशेषात्मनिष्ठम् पूर्वाभ्यस्तं निर्विशेषात्मनिष्ठम् स्तोत्रश्रेष्ठं स्तोत्रश्रेष्ठं सोऽन्वगादीत् परात्मन् स्तोत्रश्रेष्ठं सोऽन्वगादीत् परात्मन्. Now let us sing the full sloka slowly. आर्तिव्यक्त प्राक्तनज्ञानभक्तिः शुण्डोत्क्षिप्तैः पुण्डरीकैः समर्चन् पूर्वाभ्यस्तं निर्विशेषात्मनिष्ठम् स्तोत्रश्रेष्ठं सोऽन्वगादीत् परात्मन्. Now let us repeat the full sloka slowly. आर्तिव्यक्त प्राक्तनज्ञानभक्तिः शुण्डोत्क्षिप्तैः पुण्डरीकैः समर्चन् पूर्वाभ्यस्तं निर्विशेषात्मनिष्ठम् स्तोत्रश्रेष्ठं सोऽन्वगादीत् परात्मन्. Now let us practice how we should sing in the Parayanams. This version will be little bit faster, okay? आर्तिव्यक्त प्राक्तनज्ञानभक्तिः शुण्डोत्क्षिप्तैः पुण्डरीकैः समर्चन् पूर्वाभ्यस्तं निर्विशेषात्मनिष्ठम् स्तोत्रश्रेष्ठं सोऽन्वगादीत् परात्मन्. सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्दा. कृष्णा गुरुवायूरप्पा चरणम्.